नमस्कारः। समसामयिकभारतं शिक्षा च इति शिक्षाशास्त्री द्वितीयवर्षस्य पाठशिक्षणे भवतां सर्वेषां हार्दम् अभिनन्दनम्। वयम् अस्य विषयस्य 4.2 अन्वितिम् अद्य पठिष्यामः। स्त्रीशिक्षा सम्प्रत्ययः, आवश्यकता, उद्देश्यानि, समस्याः समाधानानि च एते अंशाः अत्र पृष्टाः सन्ति। अत्र प्राचीनभारते स्त्रीशिक्षा इति सम्प्रत्ययं स्पष्टयामः चेत् गार्गी, घोषा, मैत्रेयी, आत्रेयी, शकुन्तलादिन्यः विदुषी महिलाः अस्माकं प्राचीनसाहित्ये प्राप्यन्ते। अतः ज्ञानं भवति यत् काचित् संकल्पना स्पष्टा भवति यत् प्राचीनभारते अपि स्त्रीशिक्षायाः प्रचलनम् आसीत्। अतः एतद् स्पष्टम्। इतः परं मुस्लिमभारते स्त्रीशिक्षा अत्र पश्यामः चेत् इतिहासं परिशीलयामः तर्हि हिन्दू मुस्लिम उभयोः पर्दा प्रथा कारणात् लघवी बालिकाभ्यः एव शिक्षा इति यत्र उल्लेखः प्राप्यते। शाही गृह विदुष्यः रजिया सुल्ताना, चांद सुल्ताना, गुलबदन बेगमादिन्यः हिन्दू विदुष्यः रूपमतिः, रानी दुर्गावती, अहिल्याबाई इति तस्मिन् काले एतासां परिचयः विदुषी महिलाः रूपेण प्राप्यते। पुनः ब्रिटिश भारते यदि परिशीलनं कुर्मः तर्हि भारते शिक्षा संदर्भे अस्माकं पार्श्वे आङ्ग्लकाले महिला शिक्षा अनावश्यकी इति कारणात् अधिकावधानं न, अर्थात् आङ्ग्लीयानां वा कालः यदा आसीत् तदा महिला शिक्षा निमित्तम् अनिवार्यता अथवा एतद् अनावश्यकम् इति चिन्तनम् आसीत्। तस्मात् अधिकम् अवधानम् अत्र स्त्रीशिक्षायाः सन्दर्भे न आसीत्। कालान्तरे परिवर्तनम् आगतम्। 1882 हंटर आयोगस्य अनन्तरम् अत्र परिवर्तनं दृश्यते। अतः एतादृशी अस्माकम् इतिहासस्य महिलाशिक्षा सन्दर्भे संकल्पना वर्तते। ततः परं स्वतन्त्रभारते स्त्रीशिक्षासन्दर्भे वयं परिचिताः एव स्मः। राष्ट्रीय महिला शिक्षा समितिः 1958 एतद् विशिष्य महिलानां कृते एतस्याः समितेः रचना अभवत्। पुनः राष्ट्रीय महिला शिक्षा परिषद एतस्याः अपि घटनम् अभवत् 1959 इत्यस्मिन् वर्षे। हंसा मेहता समिति, अत्र समितेः नाम एव हंसा मेहता नाम, महिला नाम्ना समिति रचना अस्ति 1962। पुनः कोठारी कमीशन स्त्री शिक्षा, अत्र कोठारी कमीशन सन्दर्भे अपि अर्थात् एतस्मिन् अपि आयोगे 1964-66 अत्रापि स्त्री शिक्षायाः कृते पृथक्तया शीर्षकं कल्पितमस्ति। पुनः राष्ट्रीय शिक्षा नीतिः अर्थात् नवशिक्षा नीतिः 1986, अत्रापि स्त्री शिक्षायाः उल्लेखः प्राप्यते। तस्मात् स्पष्टम् अस्ति एव यत् इतिहासस्य परिशीलनानन्तरमपि स्वतन्त्रभारते अपि स्त्रीशिक्षायाः इयम् अवस्था, इयं संस्तुतिः आसीत्। तदोत्तरम् आचार्य राममूर्ति समितिः 1990 महिला शिक्षा अत्रापि उल्लेखः प्राप्यते। तदोत्तरम् आवश्यकताः, अधुना स्त्रीशिक्षायाः संकल्पनां सम्प्रत्ययं वयं दृष्टवन्तः। तदोत्तरम् आवश्यकताः काः काः आसन् स्त्रीशिक्षा निमित्तं, तदर्थं सहस्रवर्षेभ्यः स्त्रीशिक्षा अधिकारः न, अत्र विवेकानन्दः वदति यत्र सहस्रवर्षेभ्यः स्त्रीशिक्षा अधिकारः न आसीत्। स्त्रीशिक्षा अर्थात् महिलानां कृते शिक्षा प्राप्तेः अधिकारः न आसीत्। एतद् विवेकानन्दस्य उल्लेखः क्वचित् ग्रन्थेषु अस्माकं शिक्षा ग्रन्थेषु प्राप्यते। नारी विवशता दशायाम् आसीत्, अर्थात् नारी विवशता दशायाम् आसीत्, तस्याः तथा स्वस्थम् अर्थात् स्वतंत्र वातावरणम् अस्मिन् सन्दर्भे शिक्षाक्षेत्रे न आसीत्। शिक्षा मार्गस्य निरीहणं कुर्वती आसीत्। अतः बहुकालतः यदि सहस्रवर्षेभ्यः स्त्रीशिक्षा अधिकारः न इति विवेकानन्दमहोदयस्य कथनं, तर्हि ततः यदि पश्यामः तर्हि शिक्षामार्गस्य निरीहणं सः सहस्रवर्षेभ्यः एव कल्पनां कुर्वती आसीत्, पश्यन्ती आसीत् यत् कदा अस्माकं कृते अपि शिक्षायाः अवसराः अथवा मार्गाः उद्घटिताः भविष्यन्ति। तदुत्तरं गृहिणी मात्रं, तस्याः जीवनं तावत् गृहिणी मात्रम् अत्र एतावत् एतस्मिन् अथवा एतस्यां परिधौ केन्द्रितम् आसीत् यत् सा मात्रं गृहिणी भवेत्। तस्याः कार्यं भित्ति ततः चतुष्पथः अन्तः अर्थात् चतुपरिधितः अन्तः अर्थात्
गृहिणी ये भवेत् गृहस्य अन्तः परिसरे तिष्ठेत् ततः बाह्य समाजे तस्याः सम्पर्कः अथवा तस्याः विचाराणाम् आदानं प्रदानं तादृशं स्वतन्त्ररूपेण न आसीत्। मुस्लिम ब्रिटिश परिस्थिति विकृतयः मुस्लिम कारणात् पुनः ब्रिटिश शासन कारणात् परिस्थिति विकृतयः अर्थात् परिस्थिति परिवर्तनम् अभवत् परिस्थितौ विकृतयः समुत्पन्नाः अनेन कारणेन इयं दशा अस्माकम् अस्ति। उद्देश्यानि कानि कानि उद्देश्यानि यत् अत्र चिन्तितं यत् महिलाशिक्षायाः अपि आवश्यकता अस्ति तर्हि महिलायाः बन्धनमुक्तिः परम्परायाः कुप्रथायाः वयं सतीप्रथा एवं भिन्न प्रथा पश्यामः तर्हि महिलायाः बन्धनमुक्तिः इति भवेत् गृहिणीमात्रं सा न तिष्ठेत् तस्याः प्रतिभायाः राष्ट्राय विश्वकल्याणाय उपयोगः भवेत्। द्वितीयं पराधीनतावातावरणं क्षम्यताम् पराधीनतावारणम् अर्थात् कथनस्य अभिप्रायः यत् तस्याः अस्वातन्त्र्यं यदासीत् तस्य अस्वातन्त्र्यस्य वारणं भवेत् सा पराधीना न तिष्ठेत् सा स्वतन्त्ररूपेण स्वीयं जीवनं जीवितुं शक्नुयात् इति भावः अत्र वर्तते। सामर्थ्यबोधः अर्थात् सामर्थ्यस्य उपयोगः तस्याः सामर्थ्यं वयम् अधुना पश्यामः वयं तु स्वतन्त्रभारते जन्म प्राप्तवन्तः अस्माकम् अनुभवः अस्माकं दिशा दशा स्पष्टा अस्माकं महिलानां सन्दर्भे प्रतिभानां सन्दर्भे अधुना तु राष्ट्रस्य विश्वस्य एव क्वचित् नेतृत्वं कुर्वन्ति अपि तु देशे तु बहुविध क्षेत्रेषु तासां योगदानम् अधुना अस्ति तद् अविस्मरणीयं वयं पश्यामः पश्यन्तः साक्षिणः वयं सर्वे अपि स्मः। अतः समाजदृष्टिपरिवर्तनं समाजस्य दृष्टिः अपि परिवर्तिता भवेत् तेषां कल्पना अपि समाजस्य कल्पना अपि स्पष्टा भवेत् यत् महिला नामात्रं गृहिणी अपि तु सा राष्ट्रीयजीवने अपि अवदानं योगदानं कर्तुम् अर्हति तस्याः सामर्थ्यम् अतुलनीयम् इति। समानता संपादनं यदि समानतायाः अधिकारसन्दर्भे दृष्टिं सारयामः तर्हि समानतायाः अधिकारात् अर्थात् सर्वेषां कृते समानजीवनं समानतायाः अधिकारः समानजीवनयापनस्य स्वातन्त्र्यम् अस्ति अतः एतत् सम्पादनम् एतस्य अनवर्थसंज्ञाप्रतिपादनम् इति एकः अभिप्रायः। द्वितीयं समस्याः काः काः आसन् यदा स्त्रीशिक्षानिमित्तं संस्कृतिः प्रदत्ता तर्हि प्रथमं रूढिवादिता समाजे अत्यन्त रूढिवादिता आसीत् यत् एषा गृहिणी एव मात्रं तिष्ठेत् तस्याः कार्यं गृहात् बहिः नास्ति। धर्मान्धता धर्मेषु अपि यथा प्रतीयते यत् महिलानां कृते वेदपठनं नास्ति महिलानां कृते पुनर्विवाहः नास्ति महिलानां कृते राष्ट्रीयकार्यम् अथवा बाह्ये वातावरणे तत्र बाह्ये सामाजिकपरिवेशे तस्याः कार्यं नास्ति तस्याः गृहेषु एव कार्यमस्ति एतादृश्यः विचारधाराः प्रवर्तन्ते स्म अतः इयं परिस्थितिः आसीत् एषा अपि क्लेशः समस्याः उत्पन्नाः। बालविवाहः बाल्यकाले एव 9 वर्षे 6 वर्षे अथवा 10मे वर्षे विवाहः भवति स्म अतः जीवने शिक्षां प्राप्य किमपि उत्तमं साधयितुम् अवसरः तस्यै न दीयते स्म एषापि समस्या। विधवा विवाहस्य अभावः आसीत् एकवारं यदि केनापि कारणेन विधवत्वं प्राप्तं तर्हि पुनः तस्याः विवाहं कृत्वा तस्यै स्वातन्त्र्यं नासीत् यत् सः स्वमनोनुकूलं जीवनं जीवितुं शक्नुयात्। पुनः सती प्रथा अपि एकं महत् कारणमासीत् अपव्ययः जायमानः यदि अस्ति पुनः अवरोधनं तस्य अवरोधनमपि करणीयमासीत्। जौनिका प्रथा पर्दा प्रथा वयं पश्यामः मुस्लिं समाजे तु अस्ति अधुना पूर्वम् अन्यत्र राज्येषु अपि क्वचित् भिन्नवर्गेषु समुदायेषु अपि इयं प्रथा अस्ति अतः सा ततः मुक्ता भवेत्। एवम् एतस्य कारणं वयं पश्यामः तर्हि शाही वंशपरम्परां मुस्लिं समाजे वयं पूर्वं पठितवन्तः तत्र कथनमासीत् यत् शाही महिलानां कृते एव स्वातन्त्र्यमासीत् अन्यत्र पर्दा प्रथा कारणात् मुस्लिं समाजे शिक्षणस्य तादृश महिलानां कृते अवसरः न आसीत् एव अतः पर्दा प्रथा अपि एकं कारणम्। अन्धविश्वासः इयमपि उपरितन पर्दा प्रथा एका समस्या अन्धविश्वासः अपि समस्यारूपेण उत्पन्नः आसीत् महान्तः अनेके क्लेशाः समाजे आसन् पुनः अन्धविश्वासरूपेण अपि काश्चन प्रथाः प्रचलन्ति स्म
बालिका शिक्षां प्रति संकुचित दृष्टि बालिकाः शिक्षां प्राप्तुं न शक्नुवन्ति तासां शिक्षां प्राप्ते किमपि नास्ति व्यर्थस्य व्ययः अस्ति कतिचन वर्षाणि यावत् पितुः गृहे उपस्थाय अनन्तरं श्वशुरालयं प्रति गच्छन्ति तस्मात् तासाम् अधिकं विशिष्य शिक्षणं न भवेत् केवलं पुत्राणाम् एव शिक्षणं भवेत् तादृशः भेदभावः अपि अस्माकं समाजे केषुचित् वर्षेषु दृश्यते स्म पूर्वं बालिका विद्यालय यातायात परीक्षा प्रणाली नीरस शिक्षण विधि उपयोगी पाठ्यक्रमाणां च अभावः अर्थात् बालिका विद्यालयानां कृते यातायातस्य असौविध्यं परीक्षा प्रणाली व्यवस्थिता न आसीत् नीरस शिक्षण विधि उपयोगी पाठ्यक्रमाणाम् अपि अभावः आसीत् के पाठ्यक्रमाः भवेयुः समानपुरुषाणां कृते महिलानां कृते समानाः पाठ्यक्रमाः तासां रुचि अनुगुणं पाठ्यक्रमाः न आसन् अतः इयमपि समस्या काचित् आसीत् पुनः प्रशासनस्य अपि अवस्था समीचीना न आसीत् तत्रापि दोषः दृश्यते स्म सर्वकारस्य अपि उपेक्षा परिलक्ष्यते स्म सर्वकारस्य अपि विशिष्य अत्र अवधानं न आसीत् अध्यापिकानामपि अभावः आसीत् अध्यापिका यतः शिक्षणमेव महिलानां न आसीत् तर्हि अध्यापिकाः अपि कुतः शिक्षिकारूपेण भवेयुः तस्मात् एषः क्लेशः अपि आसीत् समाधानरूपेण किं किं चिन्तितं तर्हि विधिपरिवर्तनं कृतं पूर्वतन अस्माभिः कुप्रथाः दृष्टाः स्युः अन्धविश्वासरूपेण किमपि दृष्टं स्यात् अथवा धार्मिकान्धता धर्मान्धता किमपि अस्ति तत् सर्वमपि समाधाय यत् महिलानां कृते यथा शक्यं तथा सौकर्यं भवेत् स्वातन्त्र्यं भवेत् शिक्षा प्राप्तेः समानताधिकाराणां परिपालनं भवेत् तथा विधिषु परिवर्तनं कानून् मध्ये अपि परिवर्तनानि अनेकानि कृतानि महिला शिक्षायाः राष्ट्रीयकरणं महिला शिक्षायाः कृते राष्ट्रीयकरणम् अभवत् राष्ट्रीयस्तरे अपि ताः शिक्षां प्राप्ते किमपि नेतृत्वं कर्तुं शक्नुवन्ति किमपि राष्ट्रीयम् उत्तरदायित्वं स्वीकर्तुं तासां सामर्थ्यम् अस्ति अतः तदर्थम् अवसरः तासां कृते कृतः देशव्यापी आन्दोलनानि अभवन् सतीप्रथायाः नाशः भवेत् महिलानां कृते इयं धर्मान्धता अस्ति एषः अवस्था अस्ति इयं दशा अस्ति एषा परिस्थितिः दुःस्थितिः अस्ति तासां सर्वासामपि दुःस्थितीनाम् अपवारणं भवेत् तादृशानि देशव्यापी आन्दोलनानि यथा समये अभवन् विधिपरिवर्तनम् अस्माभिः पूर्वं दृष्टमेव पुनः एतस्य अनुवर्तनम् अभवत् क्षम्यताम् पुनः पाठ्यक्रमव्यवस्था परिवर्तनम् अर्थात् पाठ्यक्रमव्यवस्था यदि महिलानां कृते नास्ति यथा होम् सैन्स् अधुना दृश्यते ड्राइंग एव सर्वेषां कृते तत्र महिलानां कृते रुचिः नास्ति कृषिक्षेत्रस्य कृते अपि यथा हॉर्टिकल्चर एग्रिकल्चर एवं विषयाः कृषिविज्ञानं भवन्ति तथा महिलानां कृते अपि गृहविज्ञानं तादृशमपि बहु किमपि सीवन् कौशलम् एतत् सर्वमपि आगतम् ITI क्षेत्रे अपि तासां कृते अवसरः कल्पितः एतद् वयं जानीमः अधुना तु अनेके विषयाः अस्माकं पार्श्वे महिलानां कृते विद्यमान अवसररूपेण सन्ति उदाहरणरूपेण अपि सन्ति वयं कल्पयितुं शक्नुमः चिन्तयितुमपि शक्नुमः प्रशासनपरिष्कारः प्रशासनदृष्ट्या यदि परिष्कारः न आसीत् तत्र दोषः आसीत् अथवा अव्यवस्थितम् आसीत् तर्हि प्रशासनदृष्ट्या अपि व्यवस्थितीकरणं कृत्वा अधुना तासां कृते सौविध्यं सङ्कल्पितं सर्वकारनीतिपरिवर्तनं सर्वकारीयस्तरे अपि यदि समुचिता नीतिः नास्ति तर्हि तासां नीतीनां परिवर्तनं कृत्वा महिलानां कृते अनुकूलनीतिसंरचना अपि कृता अस्ति अध्यापिकापूर्ति अध्यापिकानां यदि अभावः आसीत् समाजे तर्हि उच्चशिक्षायाः अवसरं प्रदाय महिलाभ्यः तासाम् अध्यापिकारूपेण अपि अवसरः कल्पितः अध्यापिकानामपि पूर्तिः अभवत् अनेन कारणेन महिलायाः शिक्षायां स्त्रीशिक्षायाम् उत्थानम् उन्नतिः क्रमशः अभवत् एवं मित्राणि नमस्कारः अस्मिन् पाठ्यांशे एतावत् एव अग्रिमे पाठ्यांशे पुनः मिलामः धन्यवादः नमांसि।